भ्यन्तरक्षताम् गुरुवे गण्डारवन्दत्र देवताह्वानलाञ्छनम् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीसद्गुरुचरणारविन्दाभ्यां नमः। ॐ देवीं मातमतनयन्तदेवाः तां विश्वरूपाः पशवो वदन्ति सा नो इन्द्रेशमोच्चन्दुहाना धेनुर्वाकस्मान् उपसुष्टुतैतो अयं मुहूर्तः सुमुहूर्तो अस्तु। ॐ गणानान्वा गणपतिं भवामहे कविं कवीनाम् उपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनं श्रीमन्महागणपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ देवीं वाचमजनयन्तदेवाः तां विश्वरूपाः पशवो वदन्ति सा नो मन्त्रेशमोच्चन्दुहाना धेनुर्वाकस्मान् उपसुष्टुतैतो भोदेवदेवरूपस्त्वं कर्मसाक्षी ह्यविघ्नकृत् यावत् कर्मसमाप्तिः स्यात् तावत् त्वं सुस्थिरो भव। दीपदेवताभ्यो नमो नमः। प्रार्थनां समर्पयामि। अपवित्रः पवित्रो वा सर्वावस्थां गतो विवा यस्मरेत् पुण्डरीकाक्षं दवाह्याभ्यन्तरशुचिः पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्ष। ओं केशवाय नमः। ओं नारायणाय नमः। ओं माधवाय नमः। गोविन्दाय नमः। विष्णवे नमः। मधुसूदनाय नमः। त्रिविक्रमाय नमः। वामनाय नमः। श्रीधराय नमः। ओं हृषीकेशाय नमः। ओं पद्मनाभाय नमः। दामोदराय नमः। दन्तकृष्णाय नमः। वासुदेवाय नमः। ओं प्रद्युम्नाय नमः। निरुद्धाय नमः। पुरुषोत्तमाय नमः। ओं मधोक्षराय नमः। नारसिंहाय नमः। अच्युताय नमः। जनार्दनाय नमः। उपेन्द्राय नमः। हरये नमः। श्रीकृष्णाय नमः। श्रीकृष्णपरं ब्रह्मणे नमो नमः। ओं उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः एतेषाम् अविरोधेन पूजा कर्मसमारभेद आपो ज्योतिरसोमृतं ब्रह्मभूर्भुवस्वरोम् उपात्तमस्य तक्षेद्वारा श्रीपरमेश्वरप्रीत्यर्थं पूर्वोक्तं प्रतिष्ठायाम् अस्यां शुभतिथौ पूर्वसङ्कल्पितप्रकारेण अस्मिन् श्रीमहागणपतिदेवालयसन्निधौ श्रीमन्महागणपतेः श्री आचार्यसन्निधौ सङ्कल्पिता नाट्यारम्भकर्मणि श्रीमहागणपतिकृपया आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं निर्विघ्नता सिद्ध्यर्थम् उत्तरोत्तराभिवृद्ध्यर्थं श्रीगुरुगणपति महासरस्वती परिपूर्णकृपा कटाक्षसिद्ध्यर्थं प्रार्थनपूजाराधनं च करिष्ये। किञ्चनारे महामर्कं मघवं चित्रमच्च महागणपतये नमः। अविघ्नमस्तु। ओं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। वृत्तावसाने नटराजराजः ननादढक्कां नवपञ्चवारम् उद्धर्तु सिद्धान् सनकादिसिद्धान् एतद्विमर्शः शिवसूत्रजालं श्रीनटराजाय नमः। ॐ भवाय देवाय नमः। ॐ शर्वाय देवाय नमः। ॐ ईशानदेवाय नमः। पशुपतेर्देवाय नमः। ॐ रुद्राय देवाय नमः। ॐ उग्राय देवाय नमः। ॐ भीमाय देवाय नमः। महतो देवाय नमः। ॐ भवस्य देवस्य पत्न्यै नमः। ॐ शर्वस्य देवस्य पत्न्यै नमः। ईशानस्य देवस्य पत्न्यै नमः। ॐ पशुपतेर्देवस्य पत्न्यै नमः। रुद्रस्य देवस्य पत्न्यै नमः। ॐ उग्रस्य देवस्य पत्न्यै नमः। भीमस्य देवस्य पत्न्यै नमः। ॐ महतो देवस्य पत्न्यै नमः। श्री सोमेश्वराय नमः। श्री शिवचिदम्बरस्वामिने नमः। गन्धद्वारान्दुराधर्षां नित्यपुष्टाङ्गरेषणीं ईश्वरीं सर्वभूतानां कामिहो बह्वरे श्रियं श्रीनटराजस्वामिने नमः। आवाहितेभ्यः सर्वेभ्यो देवेभ्यो नमः। विलेपरार्थे चन्दनं समर्पयामि। अलङ्करणार्थे पुष्पाक्षतानि च समर्पयामि। याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिः प्रसूताः तानो मुञ्चन्त्वकुम्भसः। दिव्यधूपमाघ्रापयामि। श्रीचित्सभेशाय नमः। धूरसिधूर्वधूर्वन्दन्धूर्वतञ्जो
ओस्मानधूर्वति तन्धूर्वजं वजन्धूर्वामस्त्वं देवानामसि धूपमाघ्रापयामि उत्तेप्यस्वजातवेदो भक्तन्निरृतिं मम पशूश्च मह्यमावह जीवनं च दिशो दिशा ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् देवसवितः प्रसुवा ॐ प्राणारि स्वाहा ॐ अपानारि स्वाहा ॐ यानारि स्वाहा ॐ उदानारि स्वाहा ॐ समानारि स्वाहा ॐ ब्रह्मणे स्वाहा अमृतोपहारिणी वेद्यं निवेदयामि ॐ राजाधिराजाय प्रसह्यदाहिने नमो भजं वै श्रवणाय कुन्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः मन्त्रपुष्पाञ्जलिं समर्पयामि मङ्गलनीराजनं सन्दर्शयामि ॐ महे बुद्धिजमन्त्रं मे गोपाय यमृषजस्वजीविता विदुः रजस्सामानयजुगुंषि साहि श्रीरमृता सताम् श्रीदत्तमहेशाय नमः दिव्यमङ्गलनीराजनं सन्दर्शयामि नमस्करोमि हर नमः पार्वतीपतये हर हर महादेव ॐ भागीशाद्या सुमनसः सर्वार्थानाम् उपक्रमे यन्नत्वा कृतकृत्या स्युः तन्नमामि गजाननम् श्रीमहागणपतये नमः श्रीनटराजस्वामिने नमः प्रार्थनां समर्पयामि अनेन कृतपूजाराधनेन महागणपतिः प्रीयतां प्रीतो वरदो भवतु ॐ अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा शिरसा धारयिष्यामि रक्षस्व मां पदे पदे श्रीपरमेश्वरप्रसादं शिरसा गृह्णामि ॐ ध्रुवं ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवं धनिन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् अयं मुहूर्तः सुमुहूर्तो अस्तु सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्त आनुकूल्यता फलसिद्धिरस्तु शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति रोचनो रोचमानः शोभनः शोभमानः कल्याणः ॐ भागं देवेभ्यो विदधाद्याजन्मचन्द्रमः स्थिरति दीर्घमायुः संकल्पितकार्येषु निर्विघ्नता सिद्धिरस्तु श्रीर्वच्चस्वमाजिष्यमारोग्यमाविधा शोभमानं महीयते धान्यं धनं वशं बहुकीर्तिलाभं शतसंवत्सरं दीर्घमायुः